नमस्काराः सुहृदाः सिद्धान्तकौमुद्याः भुवादिप्रकरणपाठे सर्वेषां श्रोतॄणां स्वागतम् अस्ति। अद्य 38+100तमः पाठः प्रारभ्यते। विगते पाठे जश झष विगते पाठे कष खष शीश एतेषां त्रयाणां हिंसार्थकानां धातूनां रूपाणि भाषितानि। ततः अग्रे जश इत्यारभ्य अन्येषां हिंसार्थकानां धातूनां रूपाणि उच्यन्ते। जश धातोः जशति लिटि जजाश जेषतुः जेषुः अत्र एत्वाभ्यास लोपौ भवतः। यतोहि यद्यपि जकारस्य अभ्यासे चर्चा इति जस्त्वं भवति किन्तु तेन वैरूप्यं नायाति। तत्र वैरूप्य संपादकः एव आदेशः गृह्यते। अतः लिणनिमित्ता देशादित्वाभावात् अत्र एत्वाभ्यास लोपौ स्तः। तेन जेषतुः जेषुः जेषिथ जेषथुः जेषा जेष जेषिव जेषिमा इति रूपाणि भवन्ति। अग्रे जशिता जशिष्यति जशतु अजशत जशेत जश्यात अजशीत अजाशीत रूपद्वयम्। अतो हलादिर् लगोः इत्यनेन वृद्धि विकल्पात् लृङि अजशिष्यत। अग्रे अस्ति झष धातुः तस्य रूपाणि झषति लिटि जझाष जझषतुः जझषुः अत्र न भवतः एत्वाभ्यास लोपौ। यतोहि अत्र अभ्यासे झकारस्य किं भवति जस्त्वेन जकारः भवति तेन वैरूप्यम् आयाति। अतः लिणनिमित्तादेशादित्वात् आदेशेन वैरूप्यात् तत्र एत्वाभ्यास लोपौ न भवतः। अतः जझषतुः जझषुः जझषिथ जझषथुः जझष जझाष जझष जझषिव जझषिमा। उत्तम पुरुषेण लि नलुत्तमो वा इति विकल्पेन निद्बद्ध भावात् णित्व पक्षे वृद्धिः णित्वाभाव पक्षे वृद्ध्यभाव तेन रूपद्वयम्। अग्रे लुटि झषिता अग्रे झषिष्यति झषतु अझषत झषेत झष्यात अझषित अझाषित अझषिष्यात्। अग्रे अस्ति शश धातु। प्रथमः तालव्यः षकारः अन्त्यः मूर्धन्यः षकारः। रूपाणि शशति लिटि शशाश शेषतुः शेषुः शेषिथ शेषथुः शेष शशाश शशश शेषिव शेषिमा। उक्तम युक्तम उक्तम न वा? उत्तम पुरुष एक वचने नली रूपद्वयम् वृद्धि पक्षे शशाश वृद्ध्यभावे शशाश। अग्रे शशिता शशिष्यति शशतु अशशत शशेत शस्यात अशाशीत अशशीत अशशिष्यत। ततः अग्रे
वश धातु वर्तते। वश धातु रूपाणि वशति ववाश ववशतु। अत्र हेत्वाभ्यास लोपौ न भवता। अतः हलादेर अतः एक हल मध्ये नादेशादेर लिटि इति सूत्रेण प्राप्तस्य हेत्वाभ्यास लोपस्य निषेधो भवति। न शस दादा वादि गुणानां। वादी अयं धातुः अस्ति तस्मात् कारणात्। अग्रे वशिता वशिष्यति वशतु अवशत् वशेत वश्यात् अवशीत अवाशीत अवशिष्यत। अग्रे अस्ति मश धातुः। तस्य रूपाणि मशति ममाश मेषतु मेषुः। अग्रे मशिता मशिष्यति मशतु अमशत मशेत मश्यात अमशीत अमाशीत अमशिष्यत। तत्र ग्रंथकारेणापि केषाञ्चित् रूपाणि लिखितानि। अग्रे अस्ति रुष धातु। रुष धातोः रूपाणि अयं लघुपथः अस्ति। अतः शबादिषु सार्वधातुकेषु तासादिषु आर्धातुकेषु च उपधागुणो भवति। लटि रोषति लिटि रुरोष रुरुषतुः रुरुषुः रुरोषिथा रुरुषथुः रुरुष रुरोष रुरुशिव रुरुशिमा। लुटि इडागम विकल्प विकल्पे न भवति इडागमः। तदर्थं सूत्रमस्ति। अयं धातुः सेट् वर्तते। अतः नित्यम् इडागमः प्राप्तः अस्ति आर्धातुकस्य बलादेः इत्यनेन। तं प्राप्तं नित्यम् इडागमं बाधित्वा लुटि तासः इति विकल्पार्थं सूत्रमस्ति। किमस्ति सूत्रं? तीष सह लुभ रुष रिषः। सूत्रेऽस्मिन् पदद्वयं वर्तते। पदच्छेदः कार्यः। प्रथमं पदं वर्तते ति त इति वर्णस्य सप्तम्येकवचने रूपं ति। अग्रे पदम् अस्ति ईश सह लुभ रुष रिषः समस्तमिदम्। ईशश्च लुभश्च रुषश्च रिश्च इति ईश सह लुभ रुष रिषः। समाहार द्वन्द्वे एक वचनं भविष्यति। अतः इदं पंचम्येक वचनान्तं पदम् अस्ति। ईश सह लुभ रुष रिषः। प्रथमा बहुवचनान्तं नास्ति, अपि तु पंचम्येक वचनान्तम् अस्ति। अतः सूत्रस्य अर्थः क्रियते इच्छत्यादेः परस्य तादेः आर्धधातुकस्य इड् वा स्यात्। इट् अनुवर्तते आर्धधातुकस्य इड् बलादेः इति सूत्रात्। ततः एव आर्धधातुकस्य इत्यस्यापि अनुवृत्तिः कार्या। तस्य विशेषणं ति इति सप्तम्येक वचनान्तं वर्णग्रहणं तकार रूपस्य वर्णस्य ग्रहणम् अस्ति। अतः तत्र तदन्त विधिं बाधित्वा विशेषणे तदादि विधिर्भवति। अतः अर्थो भवति तादि तादि रूप बलाद्यार्धातुकस्य। तकार रूपो यो बल
तदादेः आर्धातुकस्य इड भवति विकल्पेन। कुत्र? ईशा सह लुभ रुष ऋषः एभ्यः धातुभ्यः परस्य तादेः तकारादेः आर्धातुकस्य तकारः वलंतरगतः वल प्रत्याहार बोध्याः ये वर्णाः सन्ति तेषु तकारः अपि एकः वर्णः अस्ति। तकार रूपो यो वल तदादेः वलादेः आर्धातुकस्य इच्छत्यादेः परस्य इडागमो भवति विकल्पेन। इच्छत्यादेः अयम् अर्थः कुतः आगतः? सूत्रे इष धातुः उल्लिखितः वर्तते। इष धातुः अनेकेषु गणेषु पठितः। दिवादौ इषगतौ धातुः वर्तते शन्विकरणः तस्य रूपं भवति लटि इष्यति। एवमेव इष धातुः तुदादौ वर्तते इषु इच्छायाम् इच्छार्थकः तुदादिः शविकरणः धातुरस्ति तस्य रूपं भवति इच्छति। अन्यः इष धातुः वर्तते इष आभीक्ष्ण्ये क्रियादौ स्नाभिकरणः तस्य रूपं भवति इष्णाति। एवं प्रकारेण त्रिषु स्थानेषु पठितः अयं धातुः। तत्र यः दिवादिगणे पठितः गत्यर्थकः इष धातुः तस्मात् परस्य तादेः आर्धातुकस्य इडागम विकल्पो नेष्टः। यतो हि वार्तिकम् अस्ति इषेश तकारे शन प्रत्ययात् प्रतिषेधः। शन विकरण विशिष्टात् इष धातोः तकारादेः प्रत्ययस्य इडागम विकल्पो नेष्टः इति वार्तिक तात्पर्यम्। तस्मात् कारणात् इच्छार्थकः यः तौदादिकः इष धातुः वर्तते तस्मात् भवति विकल्पः। अतः उक्तम् इच्छत्यादेः। इच्छार्थकः यः इष धातुः सहैव इष धातुः आभीक्ष्ण्यार्थकोऽपि ग्राह्यः। तत्र मतभेदो वर्तते आचार्याणां। केचन इच्छार्थकात् एव मन्यन्ते किन्तु ग्रंथकारस्य कौमुदीकारस्य अभिप्रायः तथा नास्ति। एतेषां मतेन दैवादिकात् एव गत्यर्थकात् इष धातोः तादेः आर्धातुकस्य इति विकल्पो न भवति। अन्यौ यौ द्वौ इष धातु वर्तेते इच्छार्थकः तौदादिकः आभीक्ष्ण्यार्थकः क्रय्यादिकश्च ताभ्यां परस्य तादेः आर्धातुकस्य इड विकल्पेन भवति। यतो हि वार्तिकेन शन विकरणादेव प्रतिषेधः अस्ति। तत्रैव भाष्यकारस्यापि अभिप्रायो ज्ञायते इति ग्रंथकारस्य कौमुदीकारस्य मतमस्ति। अन्ये ये धातवः सन्ति इष धातोः अनन्तरम् अस्ति सः सहमर्षणे धातुरस्ति भ्वादौ एव पठितः। ततः लुभ गार्ध्ये रुष ऋष अत्रैव उभौ अपि धातु वर्तेते। यदर्थं सूत्रम् इदम् उट्टङ्कितं हिंसार्थकौ तेभ्यः धातुभ्यः परस्य तकारादेः आर्धातुकस्य अर्थात् तासेः प्रत्ययस्य अन्येपि ये आर्धातुकाः तकारादयः स्युः तस्यापि इडागमो भवति विकल्पेन। अतः लुटि लकारे तासेः इडागम विकल्पे
रूपद्वयं भवति। इडागम पक्षे उपधा गुणे रुष धातोः रोषिता इति रूपम्, इडागमा भावे रोष्टा इति रूपम्। अन्यत्र तो नित्यमेव भवति इडागमः। लिटि लकारे रोषिष्यति, लोटि रोषतु, लङि अरोषत, विधिलिङि रोषेत, आशीर्लिङि रुष्यात, लुङि अरोषीत, लिङि अरोषिष्यात। एवमेव ऋष धातोः अपि लुटि लकारे इति विकल्पो भविष्यति। अन्यत्र वलाद्यार्थ धातु के विषये इडागमो नित्यं भविष्यति, यतो हि धातुरयं सेट वर्तते। अतः रूपाणि रेषति, रिरेष, रिरीषतु, रिरीषु, रिरेषिथ, रिरीषथु, रिरीष, रिरेष, रिरीषिव, रिरीषिम। लुटि इडागम पक्षे रेषिता, इडागमा भावे रेष्टा। दृटि रेषिष्यति, लोटि रेषतु, लङि अरेषत, अग्रे रेषेत, ऋष्यात, अरेषीत, अरेषिष्यत। एवं च हिंसार्थकानां सर्वेषां धातूनां रूपाणि उच्चारितानि। अत्र ग्रन्थे लिख्यते तृतीय षष्ठौ तालव्योष्मादि। तृतीयः कः? शेष धातुः। षष्ठः कः? शश धातुः। एतयोः धातोः आदिः वर्तते षकारः तालव्यः। शलः ऊष्माणः, शशः सहाः ऊष्माणः भवन्ति। षकारः ऊष्मा अपि वर्तते, तालव्यश्च वर्तते। तालव्यः इति कथनेन सर्वे तालुस्थानीयाः गृह्यन्ते। इचु यशानां तालु इकारः च वर्गः, यकारः षकारः। अतः अन्येषां व्यावृत्त्यर्थम् ऊष्मा इत्यपि उक्तम्। सप्तमो दन्त्योष्ठ्यादिः। सप्तमः कः? वश धातुः, तस्य आदिः वकारः दन्तोष्ठ्यः। वकारस्य दन्तोष्ठम् इत्युक्ते। वकारादि भ्रम निवारणाय अवर्ग तृतीयादिः नास्ति, अपितु वकारादिः वर्तते। रूपाणि कानिचित् उक्तानि। चकाश कष धातोः लिटि, चखाश खश धातोः लिटि, शिशेष शिश धातोः लिटि, शिशेषिथ लिटि मध्यम पुरुषैक वचने। अयं धातुः शिश धातुः अनिट वर्तते। अनिट्त्वेपि लिटि क्रादिनियमात् नित्यम् इडागमो भवति। अजन्तत्वाभावात् अकारवत्वाभावाच्च भारद्वाज नियमः अत्र न प्रवर्तते। अतः नित्यमेव क्रादिनियमेन इडागमः इति दर्शयितुं शिशेषिथ इति एकं रूपम् उल्लिखितम्। अग्रे श्रेष्ठा धातोः अनित्वात् तासेः इडागमो न भवति। क्सः अशिक्षत् लुङि लकारे शेष धातुः अनिट् वर्तते, किंच शलन्तः अस्ति, इगुपधश्च अस्ति। तस्मात् कारणात् सिचः स्थाने अर्थात चलेः स्थाने सिजादेशं बाधित्वा शल इगुपधा दनिटः क्सः इति सूत्रेण क्सादेशो भवति। क्सस्य कित्वात् उपधा गुणो न भवति। अतः रूपं जायते अशिक्षात्। धातोः षकारस्य मूर्धन्यस्य षढोः कः सि इति ककारादेशे ककारात् परस्य कसस्य सकारस्य मूर्धन्यादेशे कश वर्णयोगे क्ष इति रूपे अशिक्षत इति रूपं सिद्ध्यति। अतएव रूपमिदम् उल्लिखितम्। लृङि अशेक्षत इडागमा भावं दर्शयति। अग्रे जेषतुः जश धातोः लिटि
एत्वाभ्यास लोपम प्रदर्शयितुम उक्तम। जझषतुः झष धातोः एत्वाभ्यास लोपा भावम दर्शयितुम इदम रूपम उक्तम। शेषतुः शश धातोः लिटि प्रथम पुरुष द्विवचने एत्वाभ्यास लोपौ भवतः इति सूचयितुम इदम रूपम उक्तम। ववशतुः वश धातोः लिटि प्रथम पुरुष द्विवचने वादित्वात् एत्वाभ्यास लोपौ न भवतः इति प्रदर्शयति। मेषतुः मश धातोः एत्वाभ्यास लोप सद्भावं दर्शयितुम इदम रूपम उक्तम। अग्रे तीशः लुभरुषृषः इति सूत्रमस्ति। सूत्रस्य वृत्तिः उक्तैव इच्छत्यादेः परस्य तादेः आर्धातुकस्य इड्भाष्यात् लुङि रूपद्वयम् उक्तमेव। रोषिता रोष्टा रोषिष्यति अन्येषु लकारेषु नित्यम् इट भवति। एवमेव ऋष धातोः लुटि रेषिता रेष्टा इति रूपद्वयम् रेषिष्यति लिटि नित्यमेव इडागमः। एवं हिंसार्थकाः सर्वे धातवः विवृताः। अग्रे वर्तते भष भर्त्सने। अत्र भर्त्सनम् इत्यस्य अर्थः तर्जनं नास्ति, अपितु कः अर्थः अस्ति इति बोधयति। भर्त्सनं श्वरवः शूनां रवः शब्दः कुक्कुराणां बुक्कनं कुक्कुराः यत् बुक्कन्ति भौं भौं इति कुर्वन्ति तस्य शब्दस्य कृते अयं धातुः भष धातुः अस्ति। यथा कुक्कुराः बुक्कन्ति तथैव कुक्कुराः भषन्ति। मनुष्याः भाषन्ते कुक्कुराः भषन्ति। रूपाणि भषति लटि लकारे लिटि बभाष बभषतुः बभषुः अभ्यासे भकारस्य जस्त्वेन वैरूप्य संपादकः आदेशः बकारो भवति तेन एत्वाभ्यास लोपो न भवतः। लुटि भषिता अग्रे भषिष्यति भषतु अभषत भषेत भष्यात् अभाषीत अभषीत लुङि रूपद्वयम् अभषिष्यत् लृङि। अग्रे उष दाहे दाहे अर्थे तापे अर्थे उष धातुः वर्तते। अयं लघुपदः अस्ति मूर्धन्य षकारान्तः अस्ति। गुण विषये उपधा गुणो भवति। उकारस्य गुणे ओकारे लटि रूपं भवति ओषति। लिटि रूपद्वयं साधयितुं सूत्रम् उपन्यस्यते। किमस्ति सूत्रम्? उष विद जागृभ्योऽन्यतरस्याम्। अत्रापि पदद्वयं वर्तते सूत्रे। उष विद जागृभ्यः इति एकं पदं पंचमी बहुवचनान्तं ततः अन्यतरस्याम् इति द्वितीयं पदम्। अनुवृत्तिः कास् प्रत्ययादाम मंत्रे लिटि इति सूत्रात् आम इति पदस्य लिटि इति पदस्य च पदद्वयस्य अनुवृत्तिरस्ति। अतः सूत्रार्थो निष्पद्यते एभ्यो लिटि आम वा स्यात्। एभ्यः अर्थात् उष विद जागृभ्यः। तत्र पदे त्रयाणां द्वन्द्वः वर्तते। उषश्च विदश्च जागाच। जागृ शब्दस्य प्रथमैक वचने जागा इति उष विद जागरः। तेभ्यः उष विद जागृभ्यः अर्थात उष दाहे धातोः विद धातोः
जागृ धातुश्च उष धातुस्तु एक एव वर्तते जागृ धातुरपि एक एव वर्तते जागृ निद्राक्षये अदादौ जागर्ति जागर्ति जागृतः जाग्रति अदादौ आगमिष्यति उषदाहे अत्रैव वर्तते विद धातुस्तु अनेकेषु गणेषु उल्लिखितः अस्ति तदर्थं विद धातूनां संग्रहार्थं प्रसिद्धा एका कारिका विद्यते स्मर्यते कारिका कुत्र कुत्र विद धातुः वर्तते इति कारिकया गण्यते सत्तायां विद्यते ज्ञाने वेत्ति विन्ते विचारणे विन्दते विन्दति प्राप्तौ अर्थः अपि सहैव निगदितः विद्यते इति रूपं दिवादिगणे सत्तार्थकस्य विद धातोः शनि विकरणे ज्ञाने अदादिगणे विद धातोः रूपं वेत्ति लुग् विकरणः वेत्ति विन्ते विचारणे विचारणे अर्थे विद धातोः आत्मने पदे विन्ते इति प्रयोगः तत्र विकरणः कः अस्ति श्नम् विन्दते विन्दति प्राप्तौ प्राप्तौ अर्थे विदल्द्रि लाभे इति धातोः रूपद्वयम् यतो हि सः उभयपदी वर्तते परस्मै पदे विन्दति आत्मने पदे विन्दते तस्यन् लुक् श्नम् शेष्विदं क्रमात् एवं प्रकारेण चत्वारः धातवः सन्ति एकस्तु पंचमः चुरादिगणे अपि पठितः वर्तते तत्र कस्मात् विद धातोः परस्य लिटि आम् प्रत्ययो भवति तत्र विद धातुः गृह्यते आदादिकः विद ज्ञाने तस्मात् परस्य तस्मात् लिटि लकारे परे सति आम् प्रत्ययो भवति तस्मात् उष धातोः लिटि आम् प्रत्यये क्रिलिट् भूलिट् अस्लिट् इति इत्येतेषाम् अनुप्रयोगे रूपाणि भवन्ति किम् ओषाञ्चकार आमि परे उष धातोः गुणे ओषाम् इति रूपम् तस्मात् अनुप्रयोगेषु ओषाञ्चकार ओषां बभूव ओषामाश अग्रे ओषिता ओषिष्यति ओषतु औषत् ओषेत ओषेत उष्यात् औषीत औशिष्यत् लिटि लकारे आम प्रत्ययो भवति विकल्पेन आमः अभावे उष धातोः एव रूपम् उष धातोर् लिटि तिपि णलि धातोर् द्वित्वे हलादिशेषे उ उष अ उपधा गुणे उ ओष अ अभ्यासे उकारस्य अभ्यासस्यास वर्णे इति उवङ्गादेशे रूपं भवति उवोष अतुषादिषु गुणाभावात् असवर्णः अच् परो न भवति तस्मात् उवङ् अभ्यासस्य न भवति अपितु सवर्ण दीर्घो भवति तेन रूपाणि भवन्ति उवोष ऊषतुः ऊषुः उवोषिथ ऊषथुः ऊषा उवोष ऊषिव ऊषिम अन्येषु लकारेषु रूपाणि तु उक्तानि एव अतएव ग्रन्थेपि ओषाञ्चकार उवोष उषतुः उवोषिथ इति लिटि लकारे कानिचन रूपाणि उक्तानि अत्रैव भवतु पाठविरामः ओम शान्ति शान्ति शान्तिः।